मार्कण्डेय उवाच श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम् नारायण परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः आकाशराट् सुतानाथः आत्मानं मे सदावतु देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकार्येषु मङ्गाम्बाजानीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु य एतत् वज्रकवचमभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन् नित्यं मृत्युः तरति निर्भयः। मार्कण्डेय उवाच श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्। मार्कण्डेय उवाच श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम् नारायण परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः आकाशराट् सुतानाथः आत्मानं मे सदावतु देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकार्येषु मङ्गाम्बाजानीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु य एतत् वज्रकवचमभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन् नित्यं मृत्युः तरति निर्भयः। मार्कण्डेय उवाच श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्। श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रम् नारायण परब्रह्म सर्वकारणकारणम् प्रपद्ये वेङ्कटेशाख्यां तदेव कवचं मम सहस्रशीर्षा पुरुषो वेङ्कटेशः शिरोवतु प्राणेशः प्राणनिलयः प्राणं रक्षतु मे हरिः आकाशराट् सुतानाथः आत्मानं मे सदावतु देवदेवोत्तमः पायाद्देहं मे वेङ्कटेश्वरः सर्वत्र सर्वकार्येषु मङ्गाम्बाजानीश्वरः पालयेन्मामकं कर्म साफल्यं नः प्रयच्छतु य एतत् वज्रकवचमभेद्यं वेङ्कटेश्वरः सायं प्रातः पठेन् नित्यं मृत्युः तरति निर्भयः। मार्कण्डेय उवाच श्रीवेङ्कटेश्वर वज्रकवचस्तोत्रं सम्पूर्णम्।